नमस्ते प्रिय प्रेक्षकाः अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः चतुर्त्रिंशत्तम श्लोकः अहमत्र पठामि। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ। अतः श्लोकस्य पदच्छेदः इन्द्रियस्य अर्थे रागद्वेषौ व्यवस्थितौ तयोः न वशम् आगच्छेत् तौ हि अस्य परिपन्थिनौ। अनन्तरं श्लोकस्य अन्वयः इन्द्रियस्य अर्थे रागद्वेषौ व्यवस्थितौ तयोः वशं न आगच्छेत् हि तौ अस्य परिपन्थिनौ। अन्ते श्लोकस्य अस्य सारांशश्च श्रोत्रादि इन्द्रियाणां शब्दादिषु इन्द्रियविषयेषु रागद्वेषाः निश्चितरूपेण सन्ति। तेषु रागद्वेषेषु अधीनः न वर्तेत यतः ते नराणां शत्रवः भवन्ति इति श्लोकस्य सारांशः। धन्यवादः।